अथाष्टादशोऽध्यायः। मैत्रेय उवाच तदेवमाकर्ण्य जलेशभाषितम् महामनास्तद्विगणय्य दुर्मदः हरेर्विदित्वा गतिमङ्गनारदात् रसातलम् निर्विविशे त्वरान्वितः ददर्श तत्राभिजितम् धराधरम् प्रोन्नीयमानावनिम् अग्रदंष्ट्रया मुष्णन्तमक्ष्णा स्वरुचोरुणश्रिया जहास चाहो वनगोचरो मृगः आहैनमेह्यज्ञमहीम् विमुञ्जनो रसौकसाम् विश्वसृजेयमर्पिता न स्वस्ति आस्यसि अनया ममेक्षतः सुराधमा आसादितसूकरा कृते त्वं न सपत्नैः अभवाय किं भृतो यो मायया हन्त्यसुरान् परोक्षजित् त्वां योगमायाबलम् अल्पपौरुषम् संस्थाप्य मूढप्रमृजे सुहृच्छुचः त्वयि संस्थिते गदया शीर्णशीर्षणि अस्मद्बुधच्युतया ये च तुभ्यम् बलिम् हरन्तिर्षयो ये च देवाः स्वयं सर्वेण भविष्यन्त्यमूलाः स तुद्यमानो अरितुरुक्ततोमरैः दंष्ट्राग्रगाम् गाम् उपलक्ष्य भीताम् तोदम् मृशन् निरगादम्बुमध्यात् ग्राहाहतः स करेणुर्यते बहाम् तम् निःसरन्तम् सलिलादनुद्रुतो हिरण्यकेशो द्विरदम् यथा जशः करालदंष्ट्रो अशनि निस्वनो ब्रवीद गतः क्रियाम् किम् त्वसताम् विगर्हितम् स गामुदस्तात् सलिलस्य गोचरे विन्यस्य तस्याम् अददात् स्वसत्त्वम् अभिष्टुतो विश्वसृजा प्रसूनैः आपूर्यमाणो विबुधैः पश्यतोरेः परानुषक्तम् तपनीयोपकल्पम् महागतम् काञ्चन चित्रदंशम् मर्माण्यभीक्ष्णम् प्रतुदन्तम् दुरुक्तैः प्रचण्डमन्युः प्रहसन् तम् भवाशे श्रीभगवानुवाच सत्यम् वयम् भो वनगोचरा मृगा युष्मद्विदान् मृगये ग्रामसिंहान् न मृत्युपाशैः प्रतिमुक्तस्य वीरा विकत्तनम् तव गृह्णन्त्यभद्र एते वयम् न्यासहरारसौकसाम् गतः क्रियो गदया द्रावितास्ते तिष्ठामहेतापि कथञ्चिदाजौ स्थेयम् क्वयामो बलिनोत्पाद्य वैरम् त्वम् भद्रतानाम् किल यूतपाधिपो घटस्वनो अस्वस्थय आश्वनूहः संस्थाप्य चास्मान् प्रमृजाश्रुस्वकानाम् यस्वाम् प्रतिज्ञाम् नातिपिपर्त्य सभ्यः मैत्रेयमुवाच सोऽधिक्षिप्तो भगवता प्रलब्धश्चरुषाभृशम् आजहारोल्बणम् क्रोधम् क्रीड्यमानो अहिराडिव सृजन्नमर्षितश्वासान् मन्युप्रचलितेन्द्रियः आसाद्य तरसा दैत्यो गदयाभ्यहनद्धरिम् भगवांस्तु गदावेगम् विसृष्टम् रिपुणोरसि अवञ्चयत् तिरश्चीनो योगारूढैवान्तकम् पुनर्गदाम् स्वाम् आदाय भ्रामयन्तम् अभीक्ष्णशः अभ्यधावद्हरिः क्रुद्धः संरम्भात् दष्टदच्छदम् ततश्च गदया रातिम् दक्षिणस्याम् भ्रुवि प्रभुः आजग्ने सतुताम् सौम्य गदया कोविदोहनत् एवम् गदाभ्याम् गुर्वीभ्याम् हर्यक्षो हरिरेव च जिगीषया सुसंरब्धौ अन्योन्यम् अभिजग्नतुः तयोः स्पृदोः तिग्मगदा हताङ्गयोः क्षतास्रवघ्राणविवृद्धमन्व्योः विचित्रमार्गांश्चरतोर्जिगीषया व्यवादिलायामिव शुष्मिणोर्मृदः दैत्यस्य यज्ञावयवस्य माया गृहीतवाराः तनोर्महात्मनः कौरव्यमह्याम् द्विषतोर्विमर्दनम् दिदृक्षुरागात् ऋषिभिर्वृतस्वराट्
आसन्नशौण्डीरम् अपेतसाध्वसम् कृतप्रतीकारमहार्यविक्रमम् विलक्ष्य दैत्यम् भगवान् सहस्रणीः जगादनारायणम् आदिसूकरम् ब्रह्मोवाच एष ते देवदेवानाम् अङ्घ्रिमूलमुपेयुषाम् विप्राणाम् सौरभेयीणाम् भूतानाम् अप्यनागसाम् आगस्कृद्भयकृद्दुष्कृत् अस्मद्राद्धवरोऽसुरः अन्वेषन् अप्रतिरथो लोकान् अटति कण्टकः मैनम् मायाविनम् दृप्तम् निरङ्कुशम् असत्तमम् आक्रीडबालवद्देव यथाशीविषमुत्थितम् न यावदेष वर्धेत स्वाम् वेलाम् प्राप्य दारुणः स्वाम् देवमायाम् आस्ताय तावज्जह्यघमच्युत एषा घोरतमा सन्ध्या लोकच्चम्भट्करी प्रभो उपसर्पति सर्वात्मन् सुराणाम् जयमावह अधुनैषोऽभिजिन्नाम योगो मौहूर्तिको ह्यगात् शिवाय नस्त्वम् सुहृदाम् आशु निस्तरदुस्तरम् दिष्ट्यात्माम् विहितम् मृत्युम् अयमासादितः स्वयम् विक्रम्यैनम् हृदे हत्वा लोकान् आदेहि शर्मणि। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् तृतीयस्कन्धे 18 गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।